हरि ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षे यमामृतात् वन्दे देवमुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवन्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायं पूजनार्थे विलेपनार्थे चन्दनं समर्पयामि। गन्धर्वस्त्वा विश्वावसुपरि ददातु विश्वस्यारिष्ट्यै यजमानस्य परिधिरस्य अग्निर्लयीडितः श्रीखण्डं चन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम्। विलेपनार्थे चन्दनं समर्पयामि। अलङ्कारार्थे अक्षतान् समर्पयामि। अक्षन्नमी मदन्तय्यव प्रिया अधूषदा अस्तोषदस्वभानवो विप्रानविष्ठयामति योजान्वेन्द्रते हरि। हरिद्रां कुङ्कुमं सौभाग्यद्रव्यं समर्पयामि। अहीर्यवभोगैः पर्येति बाहुञ्जाया हेतिं परिबाधमानः हस्तगनो विश्वावयुणानि विद्वान् पुमान् पुमाग्नो सम्परिपादु विश्वताः। ऋतुकालोद्भवपुष्पं समर्पयामि। माल्यादीनि सुगन्धीनि मालत्यादीनि वै प्रभो मया हृतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम्। ऋतुकालोद्भवपुष्पं समर्पयामि। सायंकाले उपहारनैवेद्यं निवेदयामि।